अथ द्विनवतितमः सर्गः। ततः पौलस्त्य सचिवाः श्रुत्वा चेन्द्रजितोऽवदन् आचचक्षुरभिज्ञाय दशग्रीवाय सत्वराः। युद्धे हतो महाराज लक्ष्मणेन तवात्मजः विभीषणसहायेन विशतां नो महाद्युतिः। शूरः शूरेण संगम्य संयुगेष्वपराजितः लक्ष्मणेन हतः शूरः पुत्रस्ते विबुधेन्द्रजित्। गतः स परमाल्लोकान् शरैः संतर्प्य लक्ष्मणम् सतं प्रतिभयं श्रुत्वा वधं पुत्रस्य दारुणम्। घोरमिन्द्रजितः सङ्घे कष्मलं प्राविशन् महत् उपलभ्य चिरात् संज्ञां राजा राक्षसपुङ्गवः। पुत्रशोकाकुलो दीनो विललापाकुलेन्द्रियः आराक्षस च मुख्य मम वत्स महाबलो। जितेन्द्रम् कथमद्य त्वं लक्ष्मणस्य वशं गतः ननु त्वमिषुभिः क्रुद्धो विन्द्याः कालान्तकावपि। मन्दरस्यापि शृङ्गाणि किं पुनर्लक्ष्मणं युधि अद्य वैवश्वतो राजा भूयो बहुमतो मम। येनाद्य त्वं महाबाहो संयुक्तः कालकर्मणा एष पन्थासु योधानां सर्वामरगणेष्वपि। यः कृते हन्यते भर्तुः स पुमान् स्वर्गमृच्छति। अद्य देवगणाः सर्वे लोकपाला महर्षयः हतमिन्द्रजितं श्रुत्वा सुखं स्वप्स्यन्ति निर्भयाः। अद्य लोकास्त्रयः कृत्स्ना पृथिवी च सकानना एकेनेन्द्रजिता हीना शून्येव प्रतिभाति मे। अद्य नैरृतकन्यानां श्रोष्याम्यन्तःपुरे रवं करेणुसङ्घस्य यथा निनादं गिरिगौहरे। यौवराज्यं च लङ्कां च रक्षांसि च परन्तप मातरं मां च भार्याश्च क्व गतोऽसि विहाय नः। मम नाम त्वया वीर गतस्य यमसाधनं प्रेतकार्याणि कार्याणि विपरीते हि वर्तसे। सत्वं जीवति सुग्रीवे लक्ष्मणे च स राघवे मम शल्यमनुद्धृत्य क्व गतोऽसि विहाय नः। एवमादिविलापार्थं रावणं राक्षसाधिपम् आविवेश महान् कोपः पुत्रव्यसनसम्भवः। प्रकृत्या कोपनं येनं पुत्रस्य पुनराधयः दीप्तं सन्दीपयामासुर्घर्मेऽर्कमिव रश्मयः। ललाटे भृकुटीभिश्च सङ्गताभिर्व्यरोचत युगान्ते सह नक्रैस्तु महोर्मिभिरिवो दधिः। कोपाद् विजृम्भमाणस्य वक्त्राद् व्यक्तमिव ज्वलन् उत्पपात स धूमाग्निर्वृत्रस्य वदनादिव। स पुत्रवदसन्तप्तः शूरः क्रोधवशं गतः
समीक्ष रावणो बुद्ध्या वैदेह्या रोचयद्वधम् तस्य प्रकृत्या रक्ते च रक्ते क्रोधाग्निनापि च रावणस्य महाघोरे दीप्ते नेत्रे बभूवतुः घोरं प्रकृत्या रूपं तत् तस्य क्रोधाग्निमूर्छितं बभूव रूपं क्रुद्धस्य रुद्रस्येव दुरासदम् तस्य क्रुद्धस्य नेत्राभ्यां प्रापतन्नश्रुबिन्दवः दीपाभ्यामिव दीप्ताभ्यां सार्चिषः स्नेहबिन्दवः दन्तान् विदशतस्तस्य श्रूयते दशनस्वनः यन्त्रस्याकृष्यमाणस्य मथ्नतो दानवैरिव कालाग्निरिव संक्रुद्धो याम्यां दिशमवैक्षत तस्यां तस्यां भयत्रस्ता राक्षसाः संविलिल्यरे तमन्तकमिव क्रुद्धं चराचर चिखादिशुं वीक्षमाणं दिशः सर्वा राक्षसानोपचक्रमुः ततः परमसंक्रुद्धो रावणो राक्षसाधिपः अब्रवीद् रक्षसां मध्ये संस्तम्भयिषु राहवे मया वर्षसहस्राणि चरित्वा परमं तपः तेषु तेष्वकाशेषु स्वयंभूः परितोषितः तस्यैव तपसोऽव्युष्ट्या प्रसादाच्च स्वयंभुवः नासुरेभ्यो न देवेभ्यो भयं मम कदाचन कवचं ब्रह्म दत्तं मे यदादित्यसमप्रभं देवासुरविमर्देषु न छिन्नं वज्रमुष्टिभिः तेन मामद्य संयुक्तं रथस्थमिह संयुगे प्रतीयात् कोऽद्य मामाजौ साक्षादपि पुरन्दरः यत्तदाभिप्रसन्नेन सशरं कार्मुकं महत् देवासुरविमर्देषु मम दत्तं स्वयंभुवा अद्य तूर्यशतैर्भीमं धनुरुत्थाप्यतां मम रामलक्ष्मणयोरेव बधाय परमाहवे स पुत्रवदसन्तप्तः क्रूरः क्रोधवशं गतः समीक्ष्य रावणो बुद्ध्या सीतां हन्तुं व्यवस्यत प्रत्यवेक्षतु तां राक्षः सुघोरो घोरदर्शनः दीनो दीनस्वरान् सर्वांस्तानुवाच निशाचरान् मायया मम वत्सेन वञ्चनार्थं वनौकसां किञ्चिदेव हतं तत्र सीतेयमिति दर्शितम् तदिदं तथ्यमेवाहं करिष्ये प्रियमात्मनः वैदेहीं नाशयिष्यामि क्षत्रबन्धुमनुव्रताम् इत्येवमुक्त्वा सचिवान् खड्गमाशु परामृशत् उद्धृत्य गुणसम्पन्नं विमलाम्बरवर्चसम् निष्पपातसवेगेन सभार्यः सचिवैर्भृतः रावणः पुत्रशोकेन वृषमाकुलचेतनः संक्रुद्धः खड्गमादाय सहसा यत्र मैथिली व्रजन्तं राक्षसं प्रेक्ष्य सिंहनादं विचुक्रुषुः ऊचुश्चान्योन्यमालिङ्ग्य संक्रुद्धं प्रेक्ष्य राक्षसम् अद्यैनं तावुभौ दृष्ट्वा भ्रातरौ प्रव्यस्त
तिष्यतः। लोकपाला हि चत्वारः क्रुद्धेनानेन निर्जिताः, बहवः शत्रवश्चान्ये संयुगेष्वभिपातिताः। त्रिषु लोकेषु रत्नानि भुङ्क्ते आहृत्य रावणः, विक्रमे च बले चैव नास्त्यस्य सदृशो भुवि। तेषां सञ्जल्पमानानामशोकवनिकां गताम् अभिदुद्राव वैदेहीं रावणः क्रोधमूर्छितः। बार्यमाणः सुसंक्रुद्धः सुहृद्भिर्हितबुद्धिभिः, अभ्यधावत संक्रुद्धः क्षेग्रहो रोहिणीमिव। मैथिली रक्ष्यमाणा तु राक्षसीभिरनिन्दिता, ददर्श राक्षसं क्रुद्धं निस्त्रिंशवरधारिणम्। तं निशम्य स निस्त्रिंशं व्यथिता जनकात्मजा, निवार्यमाणं बहुशः सुहृद्भिरनिवर्तिनम्। सीता दुःखसमाविष्टा विलपन्तीदमब्रवीत्, यथायं मामभिक्रुद्धः समभिद्रवति स्वयं। बधिष्यति सनाथां मा मनाथामिव दुर्मतिः, बहुशश्चोदयामास भर्तारं मामनुव्रताम्। भार्या मम भवस्वेति प्रत्याख्यातो ध्रुवं मया, सोऽयं मामनुपस्थाने व्यक्तं नैराश्यमागतः। क्रोधमोहसमाविष्टो व्यक्तं मां हन्तुमुद्यतः, अथवा तौ नरव्याघ्रौ भ्रातरौ रामलक्ष्मणौ। मन्निमित्तमनार्येण समरेद्य निपातितौ, भैरवो हि महान्नादो राक्षसानां श्रुतो मया। बहूनामिह हृष्टानां तथा विक्रोशतां प्रियम्, अहोधिं मन्निमित्तोऽयं विनाशो राजपुत्रयोः। अथवा पुत्रशोकेन अहत्वा रामलक्ष्मणौ, विधमिष्यति मां रौद्रो राक्षसः पापनिश्चयः। हनूमतस्तु तद्वाक्यं न कृतं क्षुद्रया मया, यद्यहं तस्य पृष्ठेन तदायासमनिर्जिता। नाद्यैव मनुषो चेयं भर्तुरङ्कगता सती, मन्ये तु हृदयं तस्याः कौशल्यायाः फलिष्यति। एकपुत्राय यदा पुत्रं विनष्टं श्रोष्यते युधि। सा हि जन्म च बाल्यं च यौवनं च महात्मनः, धर्मकार्याणि रूपं च रुदति संस्मरिष्यति। निराशा निहते पुत्रे दत्त्वा श्राद्धमचेतना। अग्निमावेक्ष्यते नूनमपो वापि प्रवेक्ष्यति, धिगस्तु कुब्जामसतीं मन्थरां पापनिश्चयम्। यन्निमित्तमिमं शोकं कौशल्या प्रतिपत्स्यते, इत्येवं मैथिलीं दृष्ट्वा विलपन्तीं तपस्विनीं। रोहिणीमिव चन्द्रेण विना ग्रहवशं गताम्, एतस्मिन्नन्तरे तस्य अमात्यः शीलवान् शुचिः। सुपार्श्वो नाम मेधावी
रावणं रक्षसाम्बरं निवार्यमाणः सचिवै हृदं वचनमब्रवीत्। कथं नाम दशग्रीव साक्षाद् वैश्रवणानुज हन्तुमिच्छसि वैदेहीं क्रोधाद् धर्ममवास्य च। वेदविद्याव्रतस्नातः स्वकर्मनिरतस्तथा स्त्रियः कस्माद् वधं वीर मन्यसे राक्षसेश्वर। मैथिलीं रूपसम्पन्नां प्रत्यवेक्षस्व पार्थिव तस्मिन्नेव सहास्माभि राहवे क्रोधमुत्सृज। अभ्युत्थानं त्वमद्यैव कृष्णपक्षचतुर्दशी कृत्वा निर्याह्यमावास्यां विजयाय बलैर्वृतः। शूरो धीमान् रथी खड्गे रथप्रवरमास्थितः हत्वा दाशरथिं राम भवान् प्राप्स्यति मैथिलीम्। स तद्दुरात्मा सुहृदा निवेदितं वचः सुधर्म्यं प्रतिगृह्य रावणः। गृहं जगामाथ ततश्च वीर्यवान् पुनः सभां च प्रययौ सुहृद्वृतः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे द्विनवतितमः सर्गः।